श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठानं ब्रह्मणां ब्रह्मणस्पदाय शृण्वन्नोतिभिस्त्रीवसादनम् प्रणो देवी सरस्वती वाजे गर्भाजिनीवती धीनामवित्र्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यदागन्तु यज्ञम् अवं देवीर्षाणाघृताजी शग्मान् नो वाचमुषति शृणोतु। ॐ वाग्देव्यै नमः। ध्रुवन्ते राजावरुणो ध्रुवन्ते बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्चराष्ट्रन्धायता ध्रुवम् पर्वत इवाविजातैः इन्द्रैः ध्रुवस्तिष्ठा यः राष्ट्रमुधारय अभेष्मगन्यतः असरे सन्तशत्रवः इन्द्रयोर्ग्रहारिष्ठा देवीं वाचमजनयन्त देवाः आं विश्वरूपा उपशमो वदन्ति सामो मन्द्रे नमो विदन्धुहाना तेरुवागस्मानुपदिष्टदेतो आरम्भकालमुहूर्तस्तु मुहूर्तो अस्वित्यनु गृह्णन्तु। ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। बोधिपदे विरूपस्थं कर्म साक्षीर्यविघ्नकृत् यावत् कर्म समाप्ति स्यात् तावत् त्वं सुस्थिरो भव। दीपमहालक्ष्मी नमः। नादशब्दमयीं घण्टां सर्वविघ्नहारिणीं भूतवेदस्य प्रीतिकारणात् आगमार्थं तु देवानां यमनार्थं तु रक्षसाम् अथ भो शुद्धिः विष्णुशक्तिसमुत्पन्ने शङ्करणे महीतले अनेकरत्नसम्पन्ने भूमिदेवि नमोऽस्तुते। पृथ्वीत्वया सदा लोका देवि त्वं विष्णुना सदा पञ्चधारे मान्ते पवित्रं गुरुशासनम् ईक्षं श्रमहाकाय कल्पान्तरहरोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमरहसि सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे अर्घ्यमेव सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे नैवेदं स्मरामि। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। ॐ श्रीमामहेश्वराभ्यां नमः। ॐ श्रीवाणीहिरण्यगर्भाभ्यां नमः। ॐ श्री सीतारामाभ्यां नमः। ॐ श्री श्रीपुरन्दराभ्यां नमः। ॐ श्री अरुन्धतिवरिष्ठाभ्यां नमः। ॐ दुर्गायै नमः। ॐ गणपतये नमः। ॐ क्षेत्रपालाय नमः। ॐ वास्तुपुरुषाय नमः। ॐ मातृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ गुरुभ्यो नमः। ॐ आचार्येभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामाधिदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वाभ्यो देवताभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्रीमद्भगवद्बोधायनाचार्येभ्यो नमः। प्रारम्भकालस्तु मुहूर्तमस्तु भवन्तो भवन्तु प्रारम्भकालस्तु मुहूर्तमस्तु विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरो शवदक्षिणे आश्वे श्रीमद्गोदावर्याः शवदक्षिणे तीरे बौद्धावतारे रामक्षेत्रे सख्यपर्वते कल्याणनगर्याम् अस्मिन् वर्तमानकालव्यवहारिके प्रभवादिषष्ठसंवत्सराणां मध्ये श्रीपराभवनाम संवत्सरस्य दक्षिणायने वर्षऋतौ श्रावणमासे शुक्ले पक्षे अद्य षष्ट्यां शुभतिथौ वासरः वासरस्तु कुजवासरयुक्तायाम् एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ अस्य यजमानस्य गोत्रोद्भवस्य शिवगोत्रोद्भवायाः जन्मनक्षत्रे जन्मराशौ जातायाः
हेमिषा काकूनाम्याः शाण्डिल्यगोत्रोद्भवस्य पूर्वफल्गुनि नक्षत्रे संहराशो जातस्य अभिजित् घोष नामधेयस्य भरद्वाजगोत्रोद्भवस्य हस्ता नक्षत्रे कन्याराशो जातस्य रामकृष्णन् नामधेयस्य कश्यपगोत्रोद्भवस्य महानक्षत्रे संहराशो जातस्य शौरभखण्डेल्वाल् नामधेयस्य अत्रिगोत्रोद्भवस्य अश्विनी नक्षत्रे मेषराशो जातस्य ऋषिकेश केसरिया नामधेयस्य वंसलगोत्रोद्भवस्य श्रवणनक्षत्रे मकरराशो जातस्य सिद्धार्थ झुंझुनवाला नामधेयस्य कुत्सस् गोत्रोद्भवायाः श्रवणनक्षत्रे मकरराशो जातायाः ईशानी रावल नाम्याः कश्यपगोत्रोद्भवस्य अश्विनी नक्षत्रे मेषराशो जातस्य आदित्यप्रकाश नामधेयस्य आत्रेयगोत्रोद्भवायाः अनुराधा नक्षत्रे वृश्चिकराशो जातायाः सुरभि शर्मा नाम्याः मिट्टलगोत्रोद्भवायाः भरणी नक्षत्रे मेषराशो जातायाः शिवांगी मिट्टल नाम्याः गोयलगोत्रोद्भवस्य पूर्वफल्गुनि नक्षत्रे सिंहराशो जातस्य अंशुल अगलवाल नामधेयस्य कपिलगोत्रोद्भवस्य रेवती नक्षत्रे मीनराशो जातस्य चंद्रकांत राठी नामधेयस्य कपिलगोत्रोद्भवायाः पुनर्वसु नक्षत्रे मिथुनराशो जातायाः सविता राठी नाम्याः कपिलगोत्रोद्भवस्य श्रवणनक्षत्रे मकरराशो जातस्य पीयूष राठी नामधेयस्य कपिलगोत्रोद्भवायाः रोहिणी नक्षत्रे वृषभराशो जातायाः दिव्या नाम्याः कपिलगोत्रोद्भवस्य उत्तराभाद्रपद नक्षत्रे मीनराशो जातस्य अथर्व नामधेयस्य हृदगोत्रोद्भवस्य शतभिषा नक्षत्रे कुम्भराशो जातस्य रामसेतु शर्मा नामधेयस्य हृदगोत्रोद्भवायाः पुष्या नक्षत्रे कर्काटकराशो जातायाः गौरी श्रीराम नाम्याः हृदगोत्रोद्भवायाः भरणी नक्षत्रे मेषराशो जातायाः अरुन्धती श्रीराम नाम्याः कश्यपगोत्रोद्भवस्य आश्लेषा नक्षत्रे कर्काटकराशो जातस्य मयूर्नामधेयस्य कश्यपगोत्रोद्भवस्य चित्रा नक्षत्रे तुलाराशो जातस्य संजित् नामधेयस्य कश्यपगोत्रोद्भवायाः चित्रा नक्षत्रे कन्याराशो जातायाः श्रेया नाम्याः कश्यपगोत्रोद्भवस्य अनुराधा नक्षत्रे वृश्चिकराशो जातस्य संजीव कुमार श्रीवास्तव नामधेयस्य कश्यपगोत्रोद्भवायाः मृगशिरा नक्षत्रे मिथुनराशो जातायाः देविश्री श्रीवास्तव नाम्याः कश्यपगोत्रोद्भवस्य आश्लेषा नक्षत्रे कर्काटकराशो जातस्य ध्रुव श्रीवास्तव नामधेयस्य विष्णुगोत्रोद्भवस्य पूर्वभाद्रपद नक्षत्रे कुम्भराशो जातस्य वेंकटेश नामधेयस्य विष्णुगोत्रोद्भवायाः चित्रा नक्षत्रे कन्याराशो जातायाः चितावेदी वेंकटेश नाम्याः विष्णुगोत्रोद्भवायाः शतभिषा नक्षत्रे कुम्भराशो जातायाः रजनी वेंकटेश नाम्याः विष्णुगोत्रोद्भवायाः भरणी नक्षत्रे मेषराशो जातायाः ऋषिका नरेश नाम्याः विष्णुगोत्रोद्भवायाः अश्विनी नक्षत्रे मेषराशो जातायाः अनुराधा नाम्याः आत्रेयगोत्रोद्भवस्य रेवती नक्षत्रे मीनराशो जातस्य नरेश जैमिनियन् नामधेयस्य आत्रेयगोत्रोद्भवानाम् आर्द्रा नक्षत्रे मिथुनराशौ संजातानां श्री गुरूणां तथा च संकल्पित सर्वेषां भक्तमहाजनानां क्षेमस्थैर्य वीर्य विजय अभय आनन्दायुरारोग्य ऐश्वर्याद्यभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणां शुभ एकादश स्थान फलप्राप्त्यर्थं नाक्षत्रदशा मार्गे क्रूरमहादशायां तत्तद्ग्रहचारपीडादोषपरिहारार्थम् अलक्ष्मीनिवारणार्थम् अष्टलक्ष्म्याः स्थैर्यदा सिद्ध्यर्थं देहे वर्तमानवर्तिष्यमान बाधमान बाधयिष्यमान सर्वरोग उपद्रवशान्त्यर्थं श्री सूर्यनारायण स्वामी प्रसाद फलसिद्ध्यर्थम् अद्य करिष्यमान अरुणपारायणाङ्गभूतं देवता सान्निध्य प्रीत्यर्थं कलितस्थापनाख्यं कर्म करिष्ये तदंग भूप्रार्थनादिषु कलितस्थापनाख्यं कर्म करिष्ये ओम ओम शांति शांति
ॐ भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनूभिः विश्वेमदेवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हर्षणेमिः स्वस्ति नो बृहस्पतिर्दधातु आमवामवः सर्वाः अस्मादितो मुदः अग्निर्गायश्च सूर्यश्च सहसञ्जस्करद्भिया आयवश्वारश्मिमदयः मरीच्यात्मानो अद्रः देवेर्भुवनसुमरीः पुत्रवत्पादमे सुता महानां निर्महाभागाः सोमहस्वः देवेर्पर्जन्यसुमरीः पुत्रवत्पादमे सुता आश्विष्टिमवारक्षः अवाश्विष्टिमवारकम् अवार्यामपरामत्यम् अमदेवीरितोहिता वज्रं देवीरधिकागश्च भुवनं देवसूमरीः आदित्यानदिं देवीं योनिनोद्भवतीषदा शिवानः सन्तमाभवन्तु दिव्या औषधयः स्मृणीका सरस्वती मादेव्यो सन्दशे स्मृतिप्रत्यक्षवैदिक्यम् नमश्चतुष्टयम् एते आदित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्मात् भुवनादधि अस्याः पाकविशेषेण स्मृतङ्कालविशेषणम् देवप्रभात्राजिले अक्षय्यास्यन्नते यथा आन्नद्योभिमायन्ति सोरस्वतेन निवर्तते एतन्नानासमुत्थानाः आरादिसंवर्धनकृष्णाः सर्वे समपयन्त्रिणम् सर्वे समाविष्टाः पूर्वस्सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेवलक्षणे अनुवशमाधिष्ठा समारोढः प्रदृश्यते संवत्सरः प्रत्यक्षेण आभिसत्वः प्रदृश्यते अटरो विद्यतं लिङ्गः एतद्वर्णलक्षणम् यत्रैतदो दृश्यते सहस्रं तत्र नीयते एकगोनिशिरोनानामुखे कृत्स्नन्तदुर्लक्षणम् उभयः सप्तेन्द्रियाणि तदनिलत्वे मानिक्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयो आश्विनोः शुक्लस्येषा भवति शुक्रन्ते अन्येभ्य जगन्ते अन्यत् शिरोभे हानीभ्यो विवासि विश्वाहिमाया असिस्वतामः भद्रादे भूषण्यहरातिरस्तुति नात्र भुवनम् न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात् एतद्मे संवत्सरस्य प्रियतमं भूयात् योऽस्य मानद्धौत्वस्य मानो भवति इदं पुण्यं पुरुष्येति अमाहरणं दद्यात् साधञ्जानागो सत्त्वतमावरेयकम् षडद्यमार्गयो देवनादि एषाविष्टानि विहितानि भावशः सात्वेरन्ते विकृतानि नोषः गोलमय्यामि विदः सखा सखायमुद्रवीत् जहागो अस्मदेशते यस्मित्याजते पुरुषायम् तस्य वाच्यविभागो अस्ति यदि कोशुनोत्यगमो शृणोमि प्रमेय सुतस्य बन्धानि रुद्ररुद्रा विद्यमानः वेदागापितामः सृष्टिष्टस्त्रिकोशकाबलिकाः शुक्लकृष्णो च शास्त्रिको सायागपते जनगक्षः सन्तोषविसः संवत्सरस्य सवितुः षड्प्रथमस्मृतः नमो नारायणे पुण्यान् अमोघश्च परिरक्षतः वेदावाच प्रयुज्यन्ते निर्मेकतमदृश्यते एतदेव विजानीयात् प्रमाणङ्कारवर्यते शेषणत्ववक्ष्यामः दूरान् तन्निबोधत शुक्लमासारुद्रगणः ग्रीष्मेण वर्तते सः इन्द्रः पृथिवीभू सर्वान्
पश्यन्ते संवत्सरात्काभिरक्षित्रे प्रतिष्ठन्ते संवत्सरे प्रतिष्ठन्ते वर्षाभ्यैत्यर्थः अक्षरखोक्षरसीमा विप्रसन्ने गणीरिके आर्ते चात्कलन्नास्ति निबोधान्निबोधता रक्षाभारिवासनुषे आदानि निबोधता अन्नश्चेयनुष्ठेया आम्बोधे हरपुरः एतावान् अनद्यत्रो मनुष्यते निबोधिमन्तो हिमन्वैव आदमन्तो मरुद्भ्याः अमुदो जेतुमिषुलभङ्गिवा सन्नद्धाः साधविषेः अमर्तस्ते मस्तिवर्णेरिव शिखासक्तमग्निनः अक्रुद्धस्य योत्सवानस्य वृद्धस्य रोहिणी हेमतश्चक्षुषे विद्यात् अश्वयोः शिवनारिव प्रकृत्यर्थं देवलोकेषु मनोनामसङ्ग्रहे
अश्वमहावेदात् सप्तसूर्यायिने पंचकर्णवास्याय नमः सप्तकर्णस्वप्नाक्षिः आश्वरिकैरवकश्यपके भूयैले निजे कुमिमहावेदं नन्दम् अश्वमहावेदत् सूर्यमण्डलं परिवर्तमानम् कार्यकालकालः यच्छन्दमहावेदम् एतज्जातहरम् राजगणपदङ्गानिहने विष्कण्णादमन्ते तस्मादिहरत्रिदवाः अमूर्तेतरे तस्मादिहारत्रिदवाः वेदाये रामपदे सप्तसोऽव्यादिभवनप्रविष्टाः तारण्वेदपथिविर्दक्षिणाय ये हस्ते सर्वे गुणमादमन्ते ऊर्जन्महानानस्फुरन्त इति सप्तत्रिसूर्या इत्याचार्याः वेदाये रामपदे सप्ततिहो नानासूर्याः सप्तहोदारविद्विदः देवा आदित्याय वस्ताः देवी सोमाभिरक्षणैः तदज्ञानाया दिग्भाजतो करोति एकै सूर्यमण्डलान्यष्टादोर्ध्वम् वेषाभवति चक्रं देवानामुदकालीनम् चक्षुर्विश्वस्य मनस्साग्नेः आकाशादिवे अन्तरिक्षम् सूर्यात्मादिकस्तपश्येति वेदमन्त्रनिलिषते आयो संवत्सरो विदः वाहत्वैर्देवरात्रि समासारिदमश्याः समासामुहूर्ताः येनास्तिविस्सया सुनिविशुद्धे आपसूर्ये समाहिताः अभ्राण्यमप्रवद्विदे विद्युत्सूर्ये समाहिताः तदवचने भूमि यज्ञासौनभवति विद्युत्सिरक्षावराभूतम् येने मे विदधे उदे विश्वना विदधे भूमि इति वत्सस्य वेदना इरामती धेनुवतीः भूतम् सूर्यवसिनी मनुषेदस्य ज्येष्ठभ्नाद्रोदसे विष्णुवेते याहत्सपतिरे मृतो मयोभैः युक्तद्विष्णोर्बलमामहो नार्येत्ते किङ्गरायणम् एको यद्धारयद्देवः वेदीरोदसे शुभे पादाद्विष्णोर्बलमामहो अक्षराद्येत्तिरुच्यते विमलाधारयद्देवः अग्नयो वायवश्चैव एतदस्य परायणम् विश्वामित्वावयम् मृत्युम् अममम् मध्यमञ्जलम् लोकम् च पुण्यमापानाम् एतत्पृच्छामि सम्प्रति अममाहुः परम् मृत्युम् अममानम् च मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्च दुरुच्यते अनाभोगाः परम् मृत्युम् आवाः संयन्ति सर्वदा आभोगास्तेव संयन्ति यत्कपुण्यकृतो जनाः ततो मध्यममायन्ति अचोर्गिञ्च सम्प्रति पृच्छामित्वापापकृतः यत्प्रयातयते यमः वर्णस्तद्ब्रह्मन् प्रब्रूहि यदिनेधासनो गृहान् नश्यपादिताः सूर्याः आहान्निर्घन्ति सर्वदा रोदस्योऽनन्तर्देशेषु तत्रन्यस्यन्ते वासवीः ये शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपान्यपादकेशासः तत्र ते योनिजाजनाः कृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानाः स्वकर्मभिः आशादिकात्रिमय इव ततः पूयन्ते वासवीः ऐवं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः
दीर्घश्रुतमो भवति कश्यपस्यापि सिद्धगमनः सिद्धागमनः तस्यैषा भवति आयुष्मिन् सप्तवासवाः रोहन्ति भूर्यारुहः ऋषिरः दीर्घश्रुतमः इन्द्रस्य धर्मो अतिथिरिति कश्यपः पश्यको भवति यः सर्वं वैपश्यतीति सौक्ष्म्यात् यथाग्नेरष्टपुरुषस्य पापईशा भवति अग्नेनय सुपथाराय अस्मान् विश्वानि देव वयुनानि विद्वान् योध्यस्मज्जुहोराणमेनः भूयिष्ठान्तेन मौक्तिं विधेमेति अग्निश्च जातवेदाश्च सोजायया प्रभुः वैश्वानरो निर्यापाश्च अग्निराधाश्च विदर्भेवाष्टमोऽग्नीनाम् एतेष्टो वसवः इति यथत्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतकार्चिश्चेति अथवा योरेकादशपुरुषस्यैकादशश्रेणस्य लब्धायमानाप्यवदाताः याश्चरासिविवैद्युताः रजनाः परुषाः श्यामाः कपिलादिलोहिताः ऊर्ध्वावपरिताश्च वेद्यैत्येकादशा नैनं वैदिको हिरस्ति य एवं वेद ततोवाचव्यासः पाराशर्यः विद्युद्गतमेवाहृतमयेत्समिति न तगामोहन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राट् अङ्गारब्रह्माणिः हस्तस्तु हस्तः विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतेत्येकादशगन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवाय रगिरः नैरङ्गरोहिरस्ति य एवं वेद गौरीर्वायसया गच्छति एकपदी द्विपदी चतुष्पदी अष्टापदी नवपदी बहुपदी सहस्राक्षरा परमेभ्यो वन्दिते आचो विशेषणम् अथ निरव्याख्याताः तान्नुक्रमिष्यामः वराहवस्वतपसः विद्युन्महतोपयः स्वापयो ग्रहमेधाश्चेत्येते ये च वेशिभिर्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति वृष्टिभिः एतैव भक्तिविपरीताः सप्तभिर्वादैर्वीताः अमोल्लोकादिभिर्हन्ति येषामेषा भवति समानवेदोदकम् उच्चैत्यवचाभिः भूमिं पर्जन्याजिन्वन्ति विवन्यवन्यक्षयति यरक्षणभोगमनम् विश्वे देवा उपासते महर्षिवस्य गोप्तारम् जमलग्निमकुर्वत जमलग्निराप्यायते छन्दोभिष्टोत्तरैः राज्ञः सोमस्य वृत्तासः ब्रह्मणा वीर्यावदा शिवाशक्तदिशो दिशः तच्छय्यो रामणीमहे गातुयज्ञाय गातुयज्ञपते दैवे स्वस्य रत्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातुते जलम् सर्वास्तु द्विपदे चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सहस्रमृगम् भूमिः परं योगसहस्रपदे अश्विना बुद्ध्यो न सत्या विश्वस्य जगदस्पति जाया भूमिपतिभ्योः वितरन्ता असुरगितः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीभुवम् शुक्रं वा मन्यद्य दतं वा मन्यत विशुरूपे अहमेभ्यो विवसः विश्वाहिताय अवसस्वधावन्तो भद्रावान् भूषणाभिहराजिरस्तो भासाद्यो चित्रो जगतो विधानो द्यावा भूमिरः सगोसखायो तावश्विना भासः स्वाहवन्मे शुभस्पति आगतको सूर्यासः युग्रो
भुज्युवश्रियोदवेहे हरिन्दगश्चिन्मब्रवा प्रमोहदर्णो विराट् नन्दीभिः अन्तरिक्षपृड्भिरबोधगाभिः विस्रः क्षभस्रः विमृगद्भिः नाहत्या भुज्युमोहतः पतङ्गैः समुद्रस्य धन्वन्नाद्रस्य वारे गृहीरधीः शतवद्विश्रश्रीः सविनारम्भयन्वन्तम् अनबध्नादिशाम्बरः आवभूरिशम्बरश्चैव सवितारे पशोऽभवत् त्रिगुंसतृप्तम् विदित्वैव बहुसोमिगिरम् वशी अन्वेतदुर्गोहक्रियान्तम् आयसोयात् सोपदृक्षुषो सुसङ्ग्रामस्तवोद्योद्योगः वाजोगाः विवादिते सदद्गोभिस्तवाद्येत्यन्ये रक्षसानन्विदाश्रे अन्वेतबलिवृत्यास्तः एवमेतोस्थो अश्विना ते एतेभ्यः पृथिव्योः अहरगर्भन्दधारे तयोरेतो वत्साहो रात्रे पृथिव्याः यो रात्रिः आविसृष्टो दम्पती एव भवतः तयोरेतो वत्सो अग्निश्चारित्रिश्च रात्रेर्वत्सः श्वेतादित्यः अन्धोऽग्निः आम्रो अरुणः आविसृष्टो दम्पती एव भवतः तयोरेतो वत्सो वृष्टश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युतादित्यश्च सा अविसृष्टो दम्पती एव भवतः तयोरेतो वत्सो उष्माचलीहारश्च वृत्रस्योष्मा वैद्युतस्य लीहारः औदावेव प्रतिपद्येते स्वेयो रात्रे गर्भिणी पुत्रेण संवसति तस्यावा एतदुल्बणम् यथातो रश्मयः यथागोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् अजयिष्टः प्रजया च परमिष्ट भवति एवं वेद एतमुद्यन्तमपियन्तम् चेति आदित्यः पुण्यस्य वत्सः अथ पवित्रान् गिरसः पवित्रवन्तः परिवाजमासते विदेशान् भग्नो अभिरक्षतिर्भृतम् महस्समुद्रम् वरुणस्त्रियोदधे हीरा इच्छे गुद्धरुणेश्वारभम् पवित्रम् ते विदतम् ब्रह्मणस्पते भृगात्राणि पर्येति विश्वतः अनन्तनो वृणधामोऽश्वरे सुधा दैत्यहन्तस्तत्सवाचः ब्रह्मा देवानाम् अथतः सद्येतदक्षुः ऋषयः सप्तात्रिष्टयत् सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन् अथतविदस्यावाश्वस्यावक्तिकामस्य अमीयरक्षाणिहितासौ च नक्कन्दकृष्णे गुहशिद्धिवेयो अरब्धानि वरुणस्य व्रतानि विशाखश्चन्द्रः नक्षत्रमेति तत्सवितुर्वृणीमहे वयम् देवस्य भोजनम् श्रेष्ठको सर्वधातमम् तुरन्धरस्य धीमहि अपाको हतसविताद्रभेन सर्वान् दिवो अन्धसः नक्षत्राण्यभवन् दृशे अस्य स्नासम्भविष्यामः नाम नामैव नाम मे नवकूसकम् तु भागस्त्यस्ति स्थावरोऽस्मि धनङ्गमः इदेक्षियस्ताहे च मया भूतान्यक्षरा वशवोपभोगानि अनोबन्ध्योऽस्म्यहम् विभुः श्रियः आमे भूताभो पश्य दक्षण्वान्न विचेतदन्तः कविर्यः पुत्रः स इमाचिकेत यस्ताविधानात् स पितुः पितावत् अन्धो मणिमविन्दत् अमरङ्गुलिरावयत् अग्रेवः प्रत्यमञ्चत् अमनिष्पा असश्चत ऊर्ध्वमूलमवाक्शाखम् वृक्षय्यावेदसम्प्रति न स जातश्रद्धध्यात् मृत्युर्मामारयादितिः हसितगोर्जितम् गीतम् वीणापणवरासितम् कृतम् जीवम् च यत्किञ्चित् अङ्गानिस्तेव विद्धिगत् अदृश्यग्रस्पृश्यध्यायत् अस्माज्जातामेनि चोदरत् पुत्रो जनृत्या वै देहः अचेतायश्च चेतनः सकन्मणिमविन्दत् सो
निर्गुलिरावयते सोऽप्येव प्रत्यवञ्चते सोऽजिह्वा असष्टदा नीतविषं विदितानगरं प्रविशेत् यदि प्रविशेत् विभोजयित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रथन्तिष्ठा एकाश्रमे प्रयोजनम् एकचक्रमे गतम् आदध्यादिगतिं विभो हरिष्यति न व्यथते नास्याक्षो याति सज्जने विश्वेतान् रोहितागिष्टाग्नेः रथे युक्त्वा तिष्ठति एकया च दशभिष्टस्वभूते द्वाभ्यामिष्टये विगोषत्या च त्रिसुभिष्टवहसे त्रिगोषता च येद्भिर्वाय विहता विमुञ्च आदविश्वप्रदविश्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णानां गर्भमाधेहि यः पुमाने इदः सिक्तमो सूर्यगतम् चन्द्रमसेरसङ्कृति बालादञ्जलयाग्रेग्यम् एकोरुभ्योच्यते असङ्ख्याताः सहस्राणि स्मर्यतेन च दृश्यते एवमेतम् निबोधत आमन्त्रेरिन्द्रहरिभिः याहि मयूररोमभिः आत्मा केचिन्निये वरुण्यवासिनः धन्देवताभिः मा मन्त्रेरिन्द्रहरिभिः याहि मयूररोमभिः आमा केचिन्निये वरुण्यवासिनः धन्देवताभिः अनुनिष्टमहद्भिश्च निकृष्टेरसमायुधैः कालेन हरित्वमापन्नैः इन्द्रायाहि सहस्रयुग अग्निर्विधाष्टिवसनः वायुश्वेतसिकध्रुवः संवत्सरो विशोवर्णैः नित्यास्ते रुद्राः सह सुब्रह्मण्यो सुब्रह्मण्यो इन्द्रायच्छायवागच्छे भाविते मेषवृषणश्वस्य मेरे औरावस्कन्दिन्नहल्यायीधाः ओषिब्राह्मणगौतमब्रुवाण रुणाश्वायरागताः वसवपृथिवीक्षितः अष्टो ऋग्वाससोऽग्नयः अटकिश्चलादवेदाश्चेत्येते आम्राश्वास्ताम्रधाः आम्रवर्णाः तथासिताः खण्डहस्ताः इदोद्धाः परागताः उक्तज्ञस्थानं प्रमाणं च पुरहित बृहस्पतिश्च सविता च विश्वरूपे विरागता रथेनोदकमत्मना अप्सुषा गिरद्वयोः उक्तो वेषो वासादूच कालामिमानमितः प्रतीज्य आसात्य इत्यश्विनोः ओन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणो भीमागूसान् चक्रे तस्यैषा भवति आश्रय विद्युते ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि योऽसो धन्वयति सर्वेषां भूतानां प्राणानादाग्रोदेति माने प्रजायामाशोना नाम प्राणानादायोदगाः असूयोस्तमेति सर्वेषां भूतानां प्राणानादायास्तमेति माने प्रजायामाशोना नाम प्राणानादायास्तङ्गाः सर्वेषां भूतानां प्राणिरापूर्यते माने प्रजायामा
भूरिष्ठाः असौ यो भक्षीयते सर्वेषां भूतानां प्राणैरभक्षीयते आमे प्रजायामा पशूनां मा मम प्राणैरभक्षेष्ठाः अमोरि नक्षत्राणि सर्वेषां भूतानां प्राणैरभप्रसर्पन्ति लोत्सर्पन्ति च माने प्रजायामा पशूनां मा मम प्राणैरभप्रसर्पन्ति इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरभप्रसर्पन्ति लोत्सर्पन्ति च आमे प्रजायामा पशूनां नाम प्राणैरभप्रसर्पन्ति इम ऋतवः सर्वेषां भूतानां प्राणैरभप्रसर्पन्ति लोत्सर्पन्ति च आमे प्रजायामा पशूनां नाम प्राणैरभप्रसर्पन्ति अहिमो संवत्सरः सर्वेषां भूतानां प्राणैरभप्रसर्पन्ति लोत्सर्पन्ति च आमे प्रजायामा पशूनां नाम प्राणैरभप्रसर्पन्ति इदमः सर्वेषां भूतानां प्राणैरभप्रसर्पन्ति लोत्सर्पन्ति च आमे प्रजायामा पशूनां नाम प्राणैरभप्रसर्पन्ति यज्ञो रात्रिः सर्वेषां भूतानां प्राणैरभप्रसर्पन्ति लोत्सर्पन्ति च आमे प्रजायामा पशूनां नाम प्राणैरभप्रसर्पन्ति ॐ भूर्भुवस्सः एतद्वो विषणं मानो विषणगोरेध्वम् अथादित्यस्याष्टपुरुषस्य सोनामादित्यानागस्थाने स्वतेजसा भानि रुद्राणामादित्यानागस्थाने स्वतेजसा भानि आदित्यानागस्थाने स्वतेजसा भानि सदानो दत्यानाम् आदित्यानागस्थाने स्वतेजसा भानि अभिदोन्वदामभिघ्नः वादवदां मरुताम् आदित्यानागस्थाने स्वतेजसा भानि भृगूणामादित्यानागस्थाने स्वतेजसा भानि विश्वेषां देवानाम् आदित्यानागस्थाने स्वतेजसा भानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्सः अश्वयो वो मिथुनं मानो मिथुनगो वेद्मम् आरोग्यस्य स्थाने स्वतेजसा भानि भ्रातस्य स्थाने स्वतेजसा भानि पटलस्य स्थाने स्वतेजसा भानि पतङ्गस्य स्थाने स्वतेजसा भानि स्वर्णरस्य स्थाने स्वतेजसा भानि ज्योतिषीमतस्य स्थाने स्वतेजसा भानि विभासस्य स्थाने स्वतेजसा भानि कश्यपस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्सः आपो मिथुनं मानो मिथुनगो रेध्वम् अथवा योरेकादशपुरुषस्यैकादशस्तेकस्य प्रधायमानानां गोरुत्राणागस्थाने स्वतेजसा भानि देवदातानां गोरुत्राणागस्थाने स्वतेजसा भानि कपिलादिवैद्युतानां गोरुत्राणागस्थाने स्वतेजसा भानि रजतानां गोरुत्राणागस्थाने स्वतेजसा भानि परुषाणागो रुद्राणागस्थाने स्वतेजसा भानि श्यामानागो रुद्राणागस्थाने स्वतेजसा भानि कपिलानागो रुद्राणागस्थाने स्वतेजसा भानि अधिरोहितानागो रुद्राणागस्थाने स्वतेजसा भानि ऊर्ध्वानागो रुद्राणागस्थाने स्वतेजसा भानि अवपदन्तानागो रुद्राणागस्थाने स्वतेजसा भानि वैद्युतानागो रुद्राणागस्थाने स्वतेजसा भानि अभ्राजमानीनागो रुद्राणीनागस्थाने स्वतेजसा भानि देवदादीनागो रुद्राणीनागस्थाने स्वतेजसा भानि आदिवैद्युतीनागो रुद्राणीनागस्थाने स्वतेजसा भानि रजतानागो रुद्राणीनागस्थाने स्वतेजसा भानि परुषाणागो रुद्राणीनागस्थाने स्वतेजसा भानि श्यामानागो रुद्राणीनागस्थाने स्वतेजसा भानि कपिलानागो रुद्राणीनागस्थाने स्वतेजसा भानि अधिरोहिणीनागो रुद्राणीनागस्थाने स्वतेजसा भानि ऊर्ध्वानागो रुद्राणीनागस्थाने स्वतेजसा भानि अवदन्तीनागो रुद्राणीनागस्थाने स्वतेजसा भानि वैद्युतीनागो रुद्राणीनागस्थाने स्वतेजसा भानि ॐ भूर्भुवस्सः रूपाणि वो मिथुनं मानो मिथुनगो रेध्वम् अथाग्नेरष्टपुरुषस्य अग्ने
पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदसोपदिश्यस्य स्थाने स्वतेजसा भानि सरोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अहिराप्रभवोपदिश्यस्य स्थाने स्वतेजसा भानि वैश्वानरस्य परदिश्यस्य स्थाने स्वतेजसा भानि नरयापरोपदिश्यस्य स्थाने स्वतेजसा भानि अग्निराजसोपदिश्यस्य स्थाने स्वतेजसा भानि विसर्पिणोपदिश्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्सुः दिशो मिथुनं मानो मिथुनमोरेध्वम् दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादे नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिशि विषादे नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतकृतविद्येते इन्द्रघोषावो वदभिः पुरस्तादुपदधता मनोजवसोः पृथुभिर्दक्षिणतो उपदधता केतावो रुद्रे पश्चादुपदधता विश्वकर्मा वादित्यैरुत्तरतो उपदधता पृष्ठावो रूपैरुपरिष्टादुपदधता सम्ज्ञानं वः पश्चादिने आदित्यः सर्वोऽग्निः पृथिव्या वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षो नक्षत्राणि स्वलोके एवाद्यर्गे एवाहिवायो एवाहीना एवाहिपूषन् एवाहिदेवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सन्तस्करन्ध्रिया वायुश्वानश्रिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसोमरीः पुत्रवत्वाय मे सुता मानां निर्महामानाः महसो महसस्वः देवे पर्जन्यसोमरीः पुत्रवत्वाय मे सुता अपाश्कृष्टिमपालक्षः अपाश्कृष्टिमपालकम् अपाग्रामपजावर्तिम् अपदेवीर्लोहिता वज्रं देवीर्वीतायुश्च भुवनं देवसोमरीः आदित्यादितिं देवीं योनाभमुदेशता भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पृष्टवारिंसत्तनोभिः यशेम देवहितैर्यायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्वेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु एतवो अरुणाशश्च ऋषयो आदर्शनाः विश्रागो शतधाहि समाहितासो सहस्रधायुषम् शिवाः शन्द्रमा भवन्तो दिव्यापोषधयः मृडेका सरस्वती नादेव्योपसन्दिवे योवान् पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावान् पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति आयुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति असो वै तपन्नमायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम्
आयतनवान् भवति एवं वेद यो आयतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद यो अपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो नामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोकाः प्रतिष्ठिताः तेषाभ्योक्ता अपागोरसमुदयकोसन् सूर्यशुक्रकोसमाभृतम् अपागोरसस्य योषः तम्बोरह्णां व्यक्तमिति इमे वै लोकाः अपागोरसः ये मुष्मिन्नादित्ये समाभृताः जगदग्निरुत्तरवेदीं खात्वा अपागोरयित्वा गुल्फलघ्नम् पुष्करवर्णे पुष्करदण्डे पुष्करेश्च सग्गस्तीर्या तस्मिन् विहायते अग्निं प्रणीयोपसमादाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सत्यगञ्चीयते असो भुवनेत्यनाहिताग्निरेताः अमभित एता अभीष्टका उपदधाति अग्निहोत्रेण ऋषपूर्णमासयोः ऋषमध्ये चातुर्मास्येषु अथो आहो सर्वेषु यज्ञकृतश्री एतद्धस्मदा आहुष्यण्डिलाः कवग्निञ्चिनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कवग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः कवग्निनित्यं प्रत्यक्षेण कवग्निञ्चिनुते नाचिकेतमग्निञ्चिन्वानः कालान् प्रत्यक्षेण कवग्निञ्चिनुते आसुरभात्तिकमग्निञ्चिन्वानः गृहः प्रत्यक्षेण कवग्निञ्चिनुते वैश्वसुतमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कवग्निञ्चिनुते उपारवाच्यमाशमग्निञ्चिन्वानः इमान् लोकान् प्रत्यक्षेण कवग्निञ्चिनुते इमारुणकेतकमग्निञ्चिन्वान इति एवासो इतश्चामुतश्चाभ्युदीपादि अविदि योऽग्नेर्विधूया वेद विधुनवान् भवति आपो वा अग्नेर्विधूयाः विधुनवान् भवति एवं वेद आपो वा इदासन् शरीरमेव तत्प्रजापतिरेकः पुष्करपर्णे समभवत् तस्याः मानसिकाः समवर्तत इदगोसुते यमिति तस्मात् यत्पुरुषो मनसाभिगच्छति अद्भाषा वदति तत्कर्मणा करोति तदेशाभ्यनोक्ता कामस्तरग्रे समवर्ततानि मनसो वेदः प्रथमै यदासीत् ततोऽवन्तमसति निरविन्दन् हृदयप्रदेश्य कवयोपदेशेति उपैनं तदुपनमति यत्कामो भवति एवं वेद तपस्तप्त्वा शरीरमधोरता तस्य यन्मागो समासीत् ततोरुणाक्रेतवो आदर्शनार्षयौषधिष्ठन् येन खाः देवैखादशाः देवालाः देवालगिर्याः योरसः सोमा अन्तरतः कूर्मं भूतकोसर्पन्तं तमब्रवीत् मम वै त्वम् आगोसा समभूत् नेत्रब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं सुसहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोपतिष्ठते ब्रवीत् मम पूर्वको समभूः अमिदं पूर्वस्त्वरिष्वेति सैलादायापः अञ्जलिना पुरस्तादुपादधात् केवाक्येवेति अनादित्यमुपतिष्ठते सा प्राचीनिके असारुणक्येतुर्दक्षिणतो पादधात् केवाक्येति अथो वा अग्निमुपतिष्ठते आदक्षिणादिके असारुणक्येतुः पश्चादुपादधात् केवाहिवायोनिति अथो वायुपतिष्ठते सा प्रतीचीनिके असारुणक्येतुरुत्तरतो पादधात् केवाहीत्रेति अथो वा इन्द्रोपतिष्ठते सोदीचीनिके असारुणक्येतुर्मध्य उपादधात् एवाहिपोषन्निति ततो वै कोशोपतिष्ठते तेन्द्रिके असारुणक्येतुर्मनिष्ठादुपादधात् एवाहि देवः इति ततो देवमनुष्याः पितरः गन्ध
शोदतिष्ठन् योद्धाये याविकृशो विपरापरन् आद्यो सदा रक्षागोऽसि पिशाचाश्चोदतिष्ठन् तस्मात् ते पराभवन् विप्लुभ्यो हि ते समभवन् तेषाभ्यणोक्ता आपो हरिद्बृहते गर्भायन् नक्षन्नधानाद्रयन्ति स्वयं तत इमेऽभ्यसृज्यन्त सर्गाः अद्यो वा जगोसमभूत् तस्मादिदगो सर्वं ब्रह्म स्वयं भिदे तस्मादिदगो सर्वकोशिथिलमिवाध्रुवमिवाभवत् प्रजापतिर्वावगत् आत्मनात्मानं विधाय तदेवानुप्राविशत् तदेशाभ्यनोक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वास्तिशोतिष्ठा प्रजापतिः प्रथमजातस्य आत्मनात्मानमभिसंविदेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति एवं वेद तदस्त्रियापो गृह्णाति चत्वारि वा अपाकूर्वकानि मेघो विद्युत् समयत्नवृष्टिः तान्येवावरुन्धे आतपजवर्ष्या गृह्णाति ताः पुरस्तादपदधाति एता वै ब्रह्मवर्चस्य आपः मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान् मुखतो ब्रह्मवर्चसतरः ऊप्या गृह्णाति तादक्षिणतो दधाति एता वै तेजस्विनी आपः एत एवास्य दक्षिणतो दधाति तस्मात् दक्षिणोऽन्तस्तेजस्वितरः सावरा गृह्णाति तां पश्चात् दधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति अहन्तेर्गृह्णाति उत्तरतो दधाति ओषसा वा एता वहन्तेर्गोद्गतिरिव आकूततिरिव धावन्ति ओष एवास्योत्तरतो दधाति तस्मादुत्तरोऽर्थोदस्थितरः भार्या गृह्णाति ताभ्यो दधाति यद्वै सम्भार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति या उपरिष्टादुपा दधाति अथो वैवल्ल्याः मनुष्यामेव प्रतिष्ठति दिक्षोपदधाति दिक्षो वा आपः अन्नं वा आपः अभ्यो वा अन्नं जायते एवाभ्योऽन्नं जायते तदवन्ते अम्मा एतवर्णाकेतवो भागदशनाशमन् तस्मादारुणकेतकः तदेशाभ्यनोक्ता एतवो अरुणाशश्च ऋणो भागदशनाः विष्ठाकोशतधाहि समाहितासो सहस्रधाय समिति शतदश्चैव सहस्रदशं प्रतिष्ठति एतमग्निञ्चिनुते योजैनमेवं वेद जानदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागो सर्वत्वाय पुष्करपर्णगोरुक्मं पुरुषमिद्युपदधाति तपो वै पुष्करपर्णं सत्यगोरुक्मः अमृतं पुरुषः एतावद्भावास्ति यावदेवास्ति तदवरुन्धे पूर्वमुपदधाति अपामेव मे धर्मवरुन्धे अथो स्वर्गस्य लोकस्य समष्टि आपमापावः सर्वाः अस्मादस्मादितो मुदः अग्निर्भागश्च सूर्यश्च सहसञ्जस्करद्भिया इति वायुवश्वारश्मिपतयः लोकं प्रणच्छिद्रं प्रण यास्य स्वः परमजाः इन्द्रघोषावो वसुभिरेवाक्येवेति पञ्चशितया प्रदधाति आर्धोऽग्निः यावादेवाग्निः तञ्जिरुते लोकं प्रणयाद्वितीयामुपदधाति पञ्चवदामि विराट् तस्यामायं पादः अन्तरिक्षं पादः यौ पादः दिशः पादः अरोरजाः पादः विराज्येव प्रतिष्ठति इदेतमग्निञ्चिरुते यौजेनमेवं वेद अग्निं गृहीयोपसमाधाय तमभिद एताभीष्टकामुपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुवन्ते चातुर्मास्येषु अथो आहुः सर्वेषु अतः स्माहार्घस्वायं भुवः सामित्रः सर्वोऽग्निरित्यनुषङ्गं मन्यामहे नानावा एतेषां वीर्याणि तमग्निञ्चिरुते सत्रियमग्निञ्चिन्बालः तमग्निञ्चिरुते सामित्रमग्निञ्चिन्बालः तमग्निञ्चिरुते नाचिकेतमग्निञ्चिन्बालः तमग्निञ्चिरुते राजुः प्रियमग्निञ्चिन्बालः तमग्निञ्चिरुते
ऐश्वसितमग्निञ्चिन्वानः कवग्निञ्चिनुते वारुवाक्यमाशुरग्निञ्चिन्वानः कवग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वानये वृषावा अग्निः वृषाणो सग्रस्पालयेत् हन्येतास्य यज्ञः तस्मान्नाविसज्यः सोत्तरवेदिषुक्तपृषिन्वेद उत्तरवेद्यागत्यग्निश्चीयते राजामश्चिन्वेद राजापत्यो वा एषोऽग्निः राजापत्याः प्रजाः प्रजावान् भवति एवं वेद अशुकामश्चिन्वेद संज्ञानं वा एतत्प्रशोनान् यथापः शोनामेव संज्ञाने किञ्चिदते शुमान् भवति एवं वेद वृष्टिकामश्चिन्वेद आपो वै वृष्टिः पर्जन्यो वर्षिको भवति एवं वेद आमयापि चिन्वेद आपो वै भेषजम् भेषजमेवास्मै करोति सर्वमायुरेति अभिजनकृश्चिन्वेद वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुतेन तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वेद एतावद्भावास्ति यावदेतत् यावदेवास्ति नवलुण्ठे तस्यैतद्व्रतम् वर्षजलभावेत् अमृतं वा आपः अमृतस्यानन्तरित्ये नाप्समोत्तरवेशं कुर्यात् न निष्ठीवेत् न विवसरस्नायात् रुह्यो वा एषोऽग्निः एतस्याज्ञेन विग्रहाय पुष्करवर्णानि हिरण्यं वा धितिष्ठेत् एतस्याज्ञेन भ्यारोहाय नगोर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः किञ्चिदते रोचेनमेवं वेद इमानुकं भुवनाशीषदेव इन्द्रश्च विश्वेशदेवाः यज्ञञ्चनस्तन्नं च प्रजां च आदित्येन्द्रः सहसीषधातु आदित्येन्द्रः सगणो मरुद्भिः अस्माकं भोज्यविदातनूनाम् आप्लवस्व आण्डे भवजमामुः सुखारेन्द्रक्रमिदना प्रतिमुञ्चस्वस्वां परम् वैजयस्वायं भुवाः ये शरीराण्यकल्पयन् एतेन कल्पयन्तो माचरेख्यास्वदे विशद उत्तिष्ठतमः स्वत्ता अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण शीतोषसः युवासवासाः अष्टाचक्रानवद्वारा एवानां पूरयोध्या तस्यावो हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः लोकेनां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्यै ब्रह्मज ब्रह्माज आयुर्कीर्तिं प्रदान्वधुः विभ्राजमानाको हरिणीं यशसा सम्परेयुतां उदको हिरण्मयीं ब्रह्मा द्वेषा पराजिता प्राणेत्यज्यामयी प्राणेत्यनाशकी यथा वृत्तरां वेति विद्वान्देवासुरानुभयान् यत्कुमारी मन्त्र्यते यद्योषिद्यर्पदर्पदा अरिष्टैयत्किञ्चित् क्रियते अग्निस्तदनुवेदति मतिनाशश्रुनाशश्चा यज्वानो येऽप्ययज्वनः स्मर्यन्तो नापेक्षन्ते इन्द्रमग्निञ्च ये विदुः सिगतायुर्संयन्ति रश्मिभिः सौरीर्वाः अस्माल्लोकादमुष्माश्च वशिभिर्नात् पृष्टिभिः अवेदवेदविदसर्पदानः ये कृष्णपुराणाये च नूतनाः अहोभिरद्भिरद्भिर्भिर्कम् यमोददात्मवसानमस्मि ब्रह्मणानृपात्पर्यः कृष्णाये च कृष्णजाः कुमारेषु कनीषु दारिणीषु जयेहुताः वेदः पीठाः आण्डपीठाः अङ्गारेषु जयेहुताः भयान् पुत्रपुत्रान् युवेहै यमराजगान् शतमिन्न शरदः अदो यद्ब्रह्मविलव ऋणाञ्च यमस्य च वरुणस्याश्विनो लग्नेः मरुतान् विभागसा कामप्रयवणं मे अस्तु सत्येवास्मि सनातनः इति नाको ब्रह्मिष्णवो राजोधनम् उत्थानावो देवी विराहिता विशेष्णीं वृद्धशेष्णीं च अवेदो निरजति मोहतः
श्वेतकुक्षम् इदम् कर्मोषबलोदरम् सदास्यासः अग्ने नाशय सन्दृशः ईर्ष्यासूये बुभुक्षा अन्यम् कृत्याञ्जलिः रथेन किमोषु कामदा अग्ने नाशय सन्दृशः पर्जन्याय प्रयायता विवस्पुत्राय मेघुषे स्मरायवसमिच्छतो इदम् पर्जन्याय स्वराजे हृदो अस्सन्तरम् तद्विलोता योभोर्वाता विश्वकृष्णयः सन्तस्ते सुविप्पला ओषधीर्देवलोकाः योगद्धमोषधीनाम् अमान्विनोत्यर्पदा पर्जन्यः पुरुषीणाम् पुनर्मामेत्येन्द्रियम् पुनरायुः पुनर्भगः पुनर्ब्राह्मणमेतुमा पुनर्द्रविणमेतुमा यन्मेन्द्रेण पृथिवीमस्कारे इदम् तत्पुनरागते दीर्घायुत्वाय वर्तसे यन्मेरेण प्रशिक्ष्यते यन्म आजायते पुनः तेन मामृतम् कुरु तेन सुप्रसरम् कुरु अभ्यस्तिरोधाजायत मम वैश्रवणः सदा धियोदेहि सर्वज्ञान्नः ये अवोष्यन्ति आश्रीं मायामेश्रवणः सहस्रबन्धुरम् पुरश्चक्रमो सहस्राश्रम् आस्थायायाहिनो बलिम् यस्मै भूतानि बलिमावहन्ति धनङ्गाभो हस्ते हिरण्यरश्माणे असामसमनो यज्ञस्य श्रियम् बिभ्रतोन्नमुखे विराजम् सुदर्शने चक्रौञ्चे च वैनाये च महागिरो सतद्वाट्टारकमन्ता सगोहार्यन्नगरन्तवा इति मन्त्राः अल्पोदपूर्वम् यदि परिपोहरेत् हिरण्यनाभेर्विदये गोभेरायायुम्बरिः सर्वभूताधिपतये नमः अहमयोर्द्वारनिष्ठेता छत्रमवीश्वरः ब्राह्मणामरिभ्यः स्मः नमस्ते अस्तु मायुषेः अस्मात् प्रविश्यान्नमध्येते अथतमग्निमादधेत यस्मिन्नेन कर्म प्रयुञ्जेत तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवः स्वः सर्वेषाम् लोकानामाधिपत्ये सीदेति अथतमग्निमिञ्जेत यस्मिन्नेन कर्म प्रयुञ्जेत तिरोधा भूः स्वाहा तिरोधा भुवः स्वाहा तिरोधा स्वाहा तिरोधा भूर्भुवः स्वाहा यस्मिन्नस्याने जगदा आहुतिर्हुता भवेयुः अभिब्राह्मणमुखीनाः अस्मिन्नकाले प्रयुञ्जेत सप्तजना देवी आस्मत्तमाजलितमाख्यापयेत् सर्वार्थाः सिद्ध्यन्ते एवं वेद शुद्ध्यन्तिकमजानता सर्वार्थाः सिद्ध्यन्ते यस्य विभातको भ्राता ममान्तरहृदये स्थितः तस्मादिमग्रविन्दम् जुहोमि त्वमेर्थान्माविदधीत् मयि स्वाहा राजाधिराजाय प्रसत्यसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः केतवो अरुणाधश्च ऋषयो वादरशनाः प्रतिष्ठाभूतचत्राणि समाहितासो सहस्रधारसम् शिवानः शन्तमा भवन्तो दिव्याः औषधयः सुमृणीका सरस्वती मादेव्यो वसन्तुषे संवत्सरमेतद्वरञ्चरेत् गौहामासो नियमस्तमासेन तस्मिन्नियमविशेषाः ऋषगणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहलहर्वाभीष्टमश्नीयात् औदुम्बरेभिस्तमिद्भिरग्निं परिचरेत् पुनर्वामेत्विन्द्रियमित्येतेनानुवाकेन बुद्धतपरिबोधाभिरद्धिक्कार्यं कुर्वीत असञ्चयान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये सङ्गमसेन क्षत्रेभ्यः
ऋतुभ्यः संवत्सराय अरुणायारुणायेतिवृतहोमाः अमर्ग्यवदादेशः अरुणाकाण्डविषयः अरण्ये भद्रं कर्णेभिर्लिप्तेजभित्ता महानाम्नेभिर्भगमोदक्षस्पर्शा अन्यद्वा शुक्लम् यथा शक्तिवान् देवर्गस्वाध्यायधर्मेण अरण्ये धीता तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येदाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवापुंसस्तनोभिः यशेम देवहि निन्दितायोः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 मंगलनीराजनं च करिष्ये ॐ समेत श्री सूर्यनारायण स्वामिने नमः मंगलनीराजनं संदर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि हरिवलपत्रपुष्पाणि समर्पयामि रक्षां धारयामि हस्तौ प्रक्षाल्य योपां पुष्पं वेद पुष्पवान् पुष्पवान् भवति पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति एवं वेद यो आयतनं वेद आयतनवान् भवति राजाधिराजाय प्रसक्तिसाहिने नमो वयं वै श्रवणाय कुर्महे समेकामान् कामकामाय मह्यम् रामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः अयं वेदोक्तमन्त्र पुष्पाञ्जलिं समर्पयामि अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां पुरुषोत्तम रक्ष मां ग्रहनायक ॐ अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेश्वरोऽयं शिवाभिवर्षणः प्रसीद प्रसादान् देषु प्रसादो अस्तु छाया संज्ञा समेत श्री सूर्यनारायण स्वामी प्रसाद फलसिद्धिरस्तु कायेन वाचा देवाध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि शतमानं भवति सदायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घतमामामतेयो यजुर्वाङ् दशमे युगे अपामर्थी यतीनां ब्रह्मा भवति सारथिः दीर्घायुष्यमस्तु उत्तरोत्तराभिवृद्धिरस्तु समस्तसन्मङ्गलानि भवन्तु श्री श्री गुरूणां परिपूर्ण अनुग्रह प्रसाद फलसिद्धिरस्तु श्री छाया संज्ञा समेत श्री सूर्यनारायण स्वामी प्रसाद फलसिद्धिरस्तु अस्तु सद्याः सन्तु यजमानस्य कामाः